नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते प्रकरणपाठे भवतां स्वागतम् अस्ति। अद्य ऊनत्रिंशदधिक-द्विशततमः पाठः प्रारभ्यते। विगते पाठे चक्षिं व्यक्तायां वाची इति धातोः अनुदात्तत्वफलं ङित्करणफलं च प्रदर्श्य यथा ग्रन्थं लटिलकारे रूपाणि उक्तानि। ततः अग्रे लिट्लकार प्रसंगे इदमपि निगदितं यत् आर्धातुके इत्यधिकारे चक्षिणः ख्याय इति सूत्रमस्ति, सहैव वालिति इति सूत्रमस्ति। तत्र भगवता भाष्यकारेण चक्षिणः ख्याय इति सूत्रे खशादिरयम् आदेशः इत्युक्तम्। किमुक्तम्? अयम् आदेशः। कः आदेशः? ख्याय आदेशः खशादिः अस्ति, अर्थात् चक्षिणः खशाय इति पठनीयम्। किञ्च पूर्वत्र सिद्धम् इत्यधिकारे णत्वप्रकरणानन्तरं शस्य यो वा इत्यपि उक्तम्, अर्थात् खशाय इति यः आदेशः तस्य यः शकारः तस्य शकारस्य विकल्पेन यकारादेशो भवति। तेन द्वौ धातु संजातौ, एकः यकारादेशपक्षे ख्याय, अपरः यकारादेशाभावे कषाय। शकारे परे खकारस्य चर्त्वेन ककारो भविष्यति। उभावपि धातु ईतौ वर्तेते, ईत्वात् उभयपदिनौ स्तः। तेन यत्तुपक्षे ख्या धातोः उभयोः पदयोः द्विविधं रूपं, यत्त्वा भावपक्षे कषा धातोः उभयोः पदयोः द्विविधं रूपम्। एवं च चतुर्विधानि रूपाणि जातानि खशादेश पक्षे। वा लिटि इति सूत्रेण लिटिलकारे खशादेशः विकल्पेन भवति। खशादेशः भावपक्षे चक्ष धातोः आत्मनेपदे ङित्वात् एकं रूपं भवति। एवं च लिटिलकारे अस्य धातोः पंचविधानि रूपाणि भवन्ति। प्रथमं खशादेशे शस्य यत्वपक्षे उभयोः अपि पदयोः रूपाणि उच्यन्ते। यत्वानन्तरं धातुः कः जातः? ख्या धातुः, आदन्तः धातुः अस्ति। अतः आदन्त धातुः यथा रूपाणि उक्तानि भ्वादिप्रकरणे पा इत्यादीनां, तथैव अस्यापि ख्या इत्यस्य रूपं भविष्यति। आत औ नलः इति नलः स्थाने औकारादेशो भवति। आतो लोप इति च इति सूत्रेण किति अजादौ प्रत्यये परतः आलोपो भवति, इति च आलोपो भवति। तेन रूपाणि भवन्ति। एवं चख्यौ चख्यतुः चख्युः, चक्षिथ चख्याथ, चख्यथुः चख्य, चख्यौ चक्षिव चक्षिम। खलि भारद्वाज नियमेन इड् विकल्पः, वमयोः क्रादिनियमेन नित्यम् इडागमः। अवगतम्? एवं आत्मनेपदे चख्ये
चख्याते चक्षिरे चक्षिषे चख्याथे चक्षिध्वे चक्षिध्वे चख्ये चक्षिवहे चक्षिमहे। एतानि रूपाणि यकारादेश पक्षे। यकारादेशा भावे कः धातुः? ककारस्य चर्त्वेन ककारे कषा कषा धातुः। अस्यापि द्वयोः पदयोः एवमेव रूपाणि भवन्ति। परस्मैपदे चक्षौ चक्षतुः चक्षुः चक्षिथ चक्षाथ चक्षथुः चक्ष चक्षौ चक्षिव चक्षिम। आत्मनेपदे चक्षे चक्षाते चक्षिरे चक्षिषे चक्षाथे चक्षिध्वे चक्षे चक्षिवहे चक्षिमहे। खशायादेश पक्षे एतानि चतुर्विधानि रूपाणि सन्ति। खशायादेशाभावे चक्षधातोः रूपाणि वक्तव्यानि। अस्य तु आत्मनेपदे एव रूपाणि भवन्ति। अतः चक्षधातोः रूपाणि भवन्ति चचक्षे चचक्षाते चचक्षिरे चचक्षिषे चचक्षाथे चचक्षिध्वे चचक्षे चचक्षिवहे चचक्षिमहे। एवं लेटि लकारे पंचविधानि रूपाणि। अन्येषु आर्धातुक लकारेषु नित्यं खशादेशो भविष्यति। षकारस्य यत्वं विकल्पेन भवति। एवं यत्वपक्षे द्वयोः पदयोः यत्वाभावपक्षे च द्वयोः पदयोः चतुर्विधानि रूपाणि भविष्यन्ति। यथा लुटि लकारे यकारादेश पक्षे ख्या धातोः रूपाणि ख्याता ख्यातारौ ख्यातारः ख्यातासि ख्यातास्थः ख्यातास्थ ख्यातास्मि ख्यातास्वः ख्यातास्मः। आत्मनेपदे ख्याता ख्यातारौ ख्यातारः ख्यातासे ख्यातासाते ख्याताद्वे ख्याताहे ख्यातास्महे ख्यातास्महे। यत्वाभाव पक्षे कषा धातोः रूपाणि कषाता कषातारौ कषातारः कषातासि कषातास्थः कषातास्थ कषातास्मि कषातास्वः कषातास्मः। आत्मनेपदे कषाता कषातारौ कषातारः कषातासे कषातासाथे कषाताद्वे कषाताहे कषातास्वहे कषातास्महे। दुटि चतुर्विधानि रूपाणि। तथैव लृटि अपि चतुर्विधानि। यकारादेश पक्षे परस्मैपदे ख्यास्यति ख्यास्यतः ख्यास्यन्ति ख्यास्यसि ख्यास्यथः ख्यास्यथ ख्यास्यामि ख्यास्यावः ख्यास्यामः। आत्मनेपदे ख्यास्यते ख्यास्येते ख्यास्यन्ते ख्यास्यसे ख्यास्येथे ख्यास्यद्वे ख्यास्ये ख्यास्यावहे ख्यास्यामहे। यकारादेशाभावे कषास्यति कषास्यतः कषास्यन्ति कषास्यसि कषास्यथः कषास्यथ कषास्यामि कषास्यावः कषास्यामः। आत्मनेपदे कषास्यते कषास्येते कषास्यन्ते कषास्यसे कषास्येथे कषास्यद्वे कषास्ये कषास्यावहे कषास्यामहे। लृटि अपि चतुर्विधानि रूपाणि। लोटि लकारे खशायादेशो नास्ति। आर्धातुक लकारे भवति आर्धातुक प्रत्यये भवति। लोट् लकारस्तु सार्वधातुकः। अतः अत्र चक्षधातोः एव रूपाणि यथा लटि तथैव एकविधानि रूपाणि। कानि रूपाणि भवन्ति लोटि? चष्टां चक्षातां चक्षतां चक्ष्व चक्षाथां चढ्वं चक्षै चक्षावहै
चक्षामहे। एवमेव लङि अपि चक्षधातोः रूपाणि अचष्ट अचक्षाताम् अचक्षत अचष्ठाः अचक्षाथाम् अचढ्वम् अचक्षि अचक्षुवहि अचक्षुमहि। अचढ्वम् इत्यत्र प्रक्रिया स्मर्यते। अचक्षध्वम् क्ष इत्यत्र यः संयोगादिः ककारः तस्य स्कोः संयोगाद्योरन्ते च इति लोपः। अचष्ध्वम् षकारयोगे धकारस्य ष्टुत्वेन ढकारः षकारस्य जस्त्वेन डकारः एवं अचढ्वम् इति रूपं। यथा लटि लटि किं रूपं भवति चढ्वे। यथा लोटि लोटि किं भवति चढ्वम्। लङि किं भवति अचढ्वम्। लङि रूपम् उक्तम्। अग्रे विधिलिङ्गि विधिलिङ्गि अपि सार्वधातुके चक्षधातोरेव रूपाणि। तत्र स्युडागमे तकारस्य थकारस्य च सुडागमे स्यूटः अपि सकारस्य सुटः अपि सकारस्य लिङ्गः सलोपोऽनन्त्यस्य इति लोपे। यत्र यत्र वल्परः तत्र तत्र यकारस्यापि लोपः लोपो व्योर्बलि इत्यनेन। एवं च सियुटि ईकारः अवशिष्यते। अचि परतस्तु ईय यकारान्तम् अवशिष्यते। धातौ प्रत्यययोगेन रूपाणि भवन्ति। चक्ष ईत सम्मेलने चक्षीत चक्षीत चक्षीयातां चक्षीरन् चक्षीथाः चक्षीयाथां चक्षीध्वं चक्षीय चक्षीवहि चक्षीमहि। अग्रे आशीर्लिङ्ग् अस्ति। आशीर्लिङ्ग् लकारः आर्धातुकः अस्ति। तत्र खिषायादेशो भविष्यति। षकारस्य विकल्पेन यकारादेशो भविष्यति। ञेत्वात् पदद्वये रूपाणि भवन्ति। अतः ख्याधातोः उभयोः पदयोः कृषाधातोश्च उभयोः पदयोः रूपाणि भवन्ति। ख्याधातोः परस्मैपदे ख्यायात् ख्यायास्तां ख्यायासुः ख्यायाः ख्यायास्तं ख्यायास्त ख्यायासं ख्यायास्व ख्यायास्म। आत्मनेपदे आत्मनेपदे तु स्युडागमो भवति सुडागमो भवति। अत्र सकारलोपस्तु नास्ति। इनः परस्य सकारस्य षत्वं भवति। सुटः सकारस्य मूर्धन्यषकारयोगे तकारस्य ष्टुत्वं भवति। तेन किं रूपं भवति ख्यासीष्ट ख्यासीयास्तां ख्यासीरन् ख्यासीष्ठाः ख्यासीयास्थां ख्यासीध्वं ख्यासीय ख्यासीवहि ख्यासीमहि। एवमेव यत्वाभावपक्षे कृषाधातोः रूपाणि परस्मैपदे कृषायात् कृषायास्तां कृषायासुः कृषायाः कृषायास्तं कृषायास्त कृषायासं कृषायास्व कृषायास्म। आत्मनेपदे कृषासीष्ट कृषासीयास्तां कृषासीरन् कृषासीष्ठाः कृषासीयास्थां कृषासीध्वं कृषासीय कृषासीवहि कृषासीमहि। अग्रे लुङि लकारे अपि आर्धातुके खिषायादेशे विकल्पेन षकारस्य यत्वे ख्याधातोः द्विविधानि रूपाणि परस्मैपदे च आत्मनेपदे च। यकारादेशाभावे कृषादाश धातोः द्विविधानि रूपाणि परस्मैपदे च आत्मनेपदे च। एवं चतुर्विधानि रूपाणि। प्रथमं ख्यादेशपक्षे अत्र चलेः स्थाने सिजादेशं बाधित्वा अङादेशो भवति। किं सूत्रमस्ति अस्यति वक्ति ख्यातिभ्यों। अस्यति वक्ति ख्यातिभ्यों इति सूत्रे पदद्वयं वर्तते।
अस्यति वक्ति ख्यातिभ्यः इति पंचमी बहुवचनान्तम् अंग इति प्रथमैकवचनान्तम् चिलेह सिच इति सूत्रात् चिलेह इति पदम् अनुवृत्तम् अर्थो भवति एभ्यः धातुभ्यः केभ्यः अस्यति वक्ति ख्याति एभ्यः त्रिभ्यः धातुभ्यः परस्य चिलेह स्थाने सिजादेशं बाधित्वा अंगादेशो भवति यत्तो पक्षे इदं सूत्रं प्रवर्तते ख्या धातोः परस्य चिलेह अङ् भवति यत्वा भाव पक्षे कषा धातोः परस्य न भविष्यति चिलेह अङि कृते अङि परे आकारस्य लोपो भविष्यति केन सूत्रेण धातोः आकारस्य लोपः केन सूत्रेण भविष्यति आतो लोप इति च अजाद्योः इङिदितोः परयः अङ् इति प्रत्ययः अजादिः अस्ति ङित् अस्ति अजादौ ङिति प्रत्यये परतः आकार लोपो भवति यथा लिटि अजादौ किति परतः भवति ख्या धातोः अङि परे धातोः आकारस्य लोपे किं रूपं जातम् अख्यत् अख्यत् अख्यताम् अख्यन् अख्यः अख्यतम् अख्यत अख्यम अख्याव अख्याम आत्मनेपदे अपि चिलेह स्थाने अङ्गादेशो भविष्यति रूपाणि भवन्ति अख्यत अख्येताम् अख्यन्त अख्यथाः अख्येथाम् अख्यध्वम् अख्ये अख्यावहि अख्यामहि क्या धातोः रूपाणि जातानि यत्वा भाव पक्षे कृषा धातोः कृषा धातोः परस्य तु चिलेः अङ्गादेशो नास्ति अतः अत्र चिलेः स्थाने सिच् भविष्यति कृषा धातोः परस्य चिलेः सिजादेशो भविष्यति धातुरयम् आकारान्तः वर्तते तो आकारान्तस्य धातोः किं भवति लुङि लकारे सगागमो भवति सग आगमः भवति धातोः केत्वात् अन्तावयवो भवति असिचश्च इडागमोऽपि भवति धातुस्तु अनिट् वर्तते किन्तु यम रम नमातां सक्च इति सूत्रेण आदन्तस्य धातोः समागमः तस्मात् परस्य सिचः इडागमश्च भवति तेन कषा धातोः सगागमे कृते कषास् इति धातुः जातः सिचः इडागमे इस् इति रूपं जातं तेः इकारलोपे अपृक्त तकारस्य अस्ति सिचो पृक्ते इति ईडागमे रूपं जातम् अ कषास् इ स इ त इट इति इति सलोपे इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्ण दीर्घे किं रूपं जातम् अक्षास् इ त सम्मेलने अक्षासीत् किं रूपं जातम् अक्षासीत् द्विवचनादौ सकार लोप प्रसंगो नास्ति इति परे भवति सकार लोपः इट इति द्विवचने बहुवचने अपृक्तः नास्ति अतः ईडागमः नास्ति अतः सिचः सकार लोपो न भवति सिचः ईडागमे धातोः संगागमे अ शास् इस् ताम सम्मिलने अक्षासिस्ताम सकारस्य षत्वे तकारस्य मूर्धन्ये ष्टुत्वे टकारे रूपं किं जातम् अक्षासिष्टाम् अक्षासीत् अक्षासिष्टाम् अक्षाशिशुः अक्षासीः अक्षाशिष्टम् अक्षाशिष्ट अक्षाशिषम् अक्षाशिष्व अक्षाशिष्मा परस्मैपदे एतानि रूपाणि आत्मनेपदे चिलेः सिजादेशे सिचः इडागम निषेधे एकाच उपदेशे नुदात्तात्
रूपाणि भवन्ति अक्षास्त अक्षासाताम् अक्षासत अक्षास्थाः अक्षासाथाम् अक्षाध्वम् अक्षासि अक्षास्वहि अक्षास्महि। चतुर्विधानि रूपाणि जातानि। अत्र वार्तिकम् उपन्यस्तं वर्जने खषाय नेष्टः। योऽयम् आर्धातुके लकारे चक्षिणः स्थाने खषाय आदेशः उक्तः स आदेशः वर्जने अर्थे सति धातोः धातूनाम् अनेकार्थत्वात् यदा अयं धातुः वर्जने अर्थे भवति तदा चक्षिणः स्थाने खषायादेशो न भवति। आर्धातुकेषु अपि लकारेषु चक्षधातोः एव रूपाणि भवन्ति। यथा उदाहरणस्वरूपम् उक्तं किं समचक्षिष्ट अर्थात् अवर्जयत्। अत्र संपूर्वकः चक्षधातुः वर्जने अर्थे वर्तते। अतः वर्जने खषायनेष्टः इति वार्तिकेन खषायादेश निषेधो भवति। तेन चक्षधातोः एव रूपाणि भवन्ति। चक्षधातुः ङित्वात् आत्मनेपदी अस्ति, अतः आत्मनेपदे रूपाणि भवन्ति। शम् इति उपसर्गयोगः अस्ति वर्जनार्थाभिव्यक्तये। तेन संपूर्वकस्यैव रूपाणि वक्तव्यानि। समचक्षिष्ट समचक्षिषाताम् समचक्षिषत समचक्षिष्ठाः समचक्षिषाथाम् समचक्षिध्वम् समचक्षिषि समचक्षिष्वहि समचक्षिष्महि। वर्जने अर्थे एवं विधानि रूपाणि भवन्ति। अग्रे लृङि लकारे लृङ् अपि आर्धातुक लकारः वर्तते। तत्रापि खषायादेशे षकारस्य विकल्पेन यत्वे यत्तुपक्षे उभयोः पदयोः रूपाणि यत्वा भावपक्षे च उभयोः पदयोः रूपाणि। यथा लृटि उक्तानि तद्वत् यकारादेश पक्षे परस्मैपदे अख्यास्यत् अख्यास्यताम् अख्यास्यन् अख्यास्यः अख्यास्यतम् अख्यास्यत अख्यास्यम् अख्यास्याव अख्यास्याम। आत्मनेपदे अख्यास्यत अख्यास्येताम् अख्यास्यन्त अख्यास्यथा अख्यास्येथाम् अख्यास्यध्वम् अख्यास्ये अख्यास्यावहि अख्यास्यामहि। यकारादेशाभाव पक्षे कषा धातोः रूपाणि अक्षास्यत् अक्षास्यताम् अक्षास्यन् अक्षास्यथा अक्षास्यतम् अक्षास्यत अक्षास्यम् अक्षास्याव अक्षास्याम। आत्मनेपदे अक्षास्यत अक्षास्येताम् अक्षास्यन्त अक्षास्यथा अक्षास्येथाम् अक्षास्यध्वम् अक्षास्ये अक्षास्यावहि अक्षास्यामहि। एवं चक्षधातोः सर्वेषु लकारेषु सर्वाणि रूपाणि निगदितानि। भवतु अत्र पाठविरामः। ओम शांति शांति शांति।